श्रीगुरुभ्यो नमः हरिः ॐ वाङ् मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितम् आविराविर्म एधि वेदस्य म आनीस्तः श्रुतं मे मा प्रहासिः अनेनाधीते होरात्रं संदधामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः हरिः ॐ अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुतभिश्चदेवैः अहं मित्रावरुणो भाविवर्म्यहमिन्द्राग्नि अहमश्नि नो भा अहं सोमम हनसं विवर्म्यहं त्वष्टा आरमूतपूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राप्ये यजमानाय सुन्वते अहं राष्ट्रे सङ्गमनि वसूनां चिकितुषे प्रथम यज्ञियानां तां मा देवाभ्यदः पुरुत्रा भूरिस्तत्र भूर्या आवेशयन्तिम् मया सो अन्नमत्तियो विपश्यति य प्राणिति य एं श्रीनोक्तु त्वम् अवन्तो भूमान्त उपक्षियन्ति श्रुधि श्रुतं श्रद्धिवं ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं कामयेत्तं तमुग्रं कृणोमि तं ब्राह्मणं तं ऋषिं तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्माद्विशेषरवेहं तवाओ